नमस्कार। संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। इससे पूर्व पाठ में हम धातुओं के बारे में जानकारी प्राप्त कर रहे थे। आज इस पाठ में हम उसी जानकारी को आगे बढ़ाते हैं। नमो नमः। नमो नमः। संस्कृत भाषा शिक्षणे सर्वेषां हार्दं स्वागतम्। पूर्वतन पाठे धातूनां विषये विवरणं क्रियमाणम् आसीत्। संस्कृते प्रायः 2000 धातवः सन्ति। ते च धातवः 10 गणेषु विभक्ताः सन्ति इति वयं ज्ञातवन्तः। के ते 10 गणाः इति चेत् भ्वादयः गणाः। तेषां सर्वेषां नामानि कस्मिंश्चित् श्लोके संगृहीतानि सन्ति। भ्वाद्यदादि जुहोत्यादिः दिवादिस्वादिरेव च तुदादिश्च रुधादिश्च तनुक्र्यादिचुरादयः इति तदपि वयं जानीमः एव। इदानीं तेषां नामानि एकवारं लिखामि। प्रथमः गणः भ्वादिः। कः प्रथमः गणः? भ्वादिः। उत्तमम्। द्वितीयः गणः कः? अदादिः। अदादिः। तृतीयः गणः कः? जुहोत्यादिः। जुहोत्यादिः। चतुर्थः गणः कः? दिवादिः। दिवादिः। कः पंचमः गणः? स्वादिः। स्वादिः। षष्ठः गणः कः? तुदादिः। तुदादिः। सप्तमः गणः? रुधादिः। अष्टमः गणः? तनादिः। नवमः गणः? क्रियादिः। 10मः अन्तिमः गणः? चुरादिः। चुरादिः। एवं भ्वादयः 10 गणाः सन्ति इति वयं पूर्वतनपाठे एव ज्ञातवन्तः। पूर्वतनपाठे एतदपि उक्तमासीत्, प्रतिगणम् एकः विकरणप्रत्ययः भवति इति। इदानीं तस्मिन् विषये वयं जानीमः। तत्र प्रथमं भ्वादिगणस्य भ्वादिभ्यः कर्तरि शप् इति शप् इति विकरणप्रत्ययः भवति। कः विकरणप्रत्ययः? शप् इति विकरणप्रत्ययः भवति। अतः भ्वादिगणः शप् विकरणः इत्यपि कथ्यते। अनन्तरम् अदादिगणस्यापि शप् भवति, परन्तु अनन्तरं शपः लुक् भवति, लोपः भवति। तदर्थम् अदादिगणः लुग् विकरणः इत्यपि कथ्यते। तृतीयः गणः जुहोत्यादिः गणः। जुहोत्यादिभ्यः श्लुः विकरणप्रत्ययः भवति। कः? श्लुः। उत्तमम्। दिवादिः गणः अग्रिमः। दिवादिभ्यः श्यन् विकरणप्रत्ययः। कः? शन्। तत्पश्चात् अस्ति स्वादिः गणः। स्वादिभ्यः
स्नुः इति विकरणप्रत्ययः। कः प्रत्ययः? श्नुः तुदादिभ्यः शः इति विकरणप्रत्ययः। कः प्रत्ययः? शः रुधादिगणस्य स्नम् इति विकरणप्रत्ययः। कः? स्नम् एवमेव तनादिगणस्य उः इति विकरणप्रत्ययः। कः? उः क्रियादिगणस्य विकरणप्रत्ययः अस्ति स्ना इति। कः? स्ना अन्ते च चुरादिः गणः अस्ति। चुरादिभ्यः निच् इति प्रत्ययः भवति। कः प्रत्ययः? निच् प्रत्ययः। एतेन क्रमेण शप् श्लू श्यन् श्नुः शः स्नम् उः स्ना निच् इति विकरणप्रत्ययाः भवन्ति। यतः मध्ये एते विकरणप्रत्ययाः सन्ति भिन्नाः भिन्नाः, तदर्थमेव क्रियापदानां रूपाणि अपि भिन्नानि भिन्नानि भवन्ति। एवञ्च भ्वादयः दशगणाः, शबादयः विकरणप्रत्ययाः इत्येतत् सर्वम् अस्माभिः ज्ञातमस्ति। हर एक गण की धातु के आगे कोई न कोई विकरण प्रत्यय जोड़ा जाता है। किस धातु के आगे कौन सा विकरण प्रत्यय जोड़ा जाता है, ये तो अब आपने जान ही लिया होगा। धातूनाम् अन्येन प्रकारेण अपि विभागः दर्शयितुं शक्यते। धातुषु केचन परस्मैपदिनः, केचन आत्मनेपदिनः, अन्ये केचन उभयपदिनः। धातवः प्रायः 2000 संख्याकाः सन्ति। तेषां विभागः एवं दर्शयितुं शक्यते। केचन धातवः परस्मैपदिनः, अन्ये केचन धातवः आत्मनेपदिनः, पुनः केचन उभयपदिनः। एकवारं वदन्तु। परस्मैपदिनः, आत्मनेपदिनः, उभयपदिनः। परस्मैपदिनां लट् लकारे प्रथमपुरुष एकवचन रूपं गच्छति, पठति, लिखति इत्यादि क्रमेण भवति। इदानीं भवत्यः अपि तादृशम् एकम् एकं क्रियापदं वदन्तु। क्रीडति, पश्यति, गिलति, चिन्तयति, खनति, हसति, निद्राति, रोदिति, धावति, उत्तमम्। दीर्यति, रक्षति, स्मरति। एवमेव आत्मनेपदिनां लट् लकारे प्रथमपुरुष एकवचन रूपं लज्जते, विद्यते, वर्तते एतेन प्रकारेण भवति। इदानीं भवत्यः अपि एकमेकं तादृशं क्रियापदं वदन्तु। रोचते, स्पन्दते, कल्पते, मन्यते, प्रवर्तते, मोदते, भाषते, ऊहते, शोभते, सहते, शङ्कते, लङ्घते। उभयपदिनां तु द्विविधम् अपि रूपं भवति।
लट् लकारे प्रथमपुरुषरूपं द्विविधम् अपि भवति। यथा करोति कुरुते, याचति याचते, गृह्णाति गृह्णीते। पूर्वतन पाठेषु वयं ज्ञातवन्तः यत् परस्मैपदिनां शत्रुप्रत्ययः भवति, आत्मनेपदिनां शानच् प्रत्ययः भवति, उभयपदिनां तु शत्रुप्रत्ययः अपि भवति, शानच् प्रत्ययः अपि भवति। अतः एव कुर्वन् कुर्वाणः इति रूपद्वयं, याचन् याचमानः, एतेन प्रकारेण रूपद्वयं भवति। परस्मैपदी, आत्मनेपदी, उभयपदी, इस प्रकार से भी धातुओं के विभाजन का तरीका है। ये तो अब आपने जान ही लिया होगा। धातूनां विभागः अन्येन क्रमेण अपि कर्तुं शक्यते। धातुषु केचन सकर्मकाः, अन्ये केचन धातवः अकर्मकाः। पुनः केचन धातवः द्विकर्मकाः। वदन्तु। सकर्मकाः, अकर्मकाः, द्विकर्मकाः। सकर्मकाः, अकर्मकाः, द्विकर्मकाः इत्यस्य ज्ञानं प्राप्तव्यं चेत् पूर्वं कर्म नाम किम् इति ज्ञातव्यं। कर्तुरीप्सिततमं कर्म इति सूत्रानुसारं कर्म नाम किम् इति वयं जानीमः एव। तथापि सुखेन अवगमनाय एवमपि वक्तुं शक्यते, क्रियापदम् उद्दिश्य कं कां किम् इति प्रश्नः करणीयः। तन्नाम द्वितीया विभक्तेः रूपं कं कां किम् इति प्रश्नः करणीयः। तस्य उत्तरं यत् लभ्यते तत् कर्म। यथा छात्रः पुस्तकं पठति, किं पठति? पुस्तकं पठति। उत्तरं किम् अस्ति? पुस्तकं। पुस्तकम् इति उत्तरम्। अतः पुस्तकं कर्म अस्ति। बालिका श्लोकं वदति, कं वदति? श्लोकं वदति। कं वदति? श्लोकं वदति। उत्तरं किम् अस्ति? श्लोकं। श्लोकः इति उत्तरम्। अतः श्लोकः इति अत्र कर्म अस्ति। अतः कं कां किम् इति प्रश्नस्य उत्तरं यत् लभ्यते तत् कर्म। तादृशस्य कर्मणः संभावना यत्र अस्ति तादृशः धातुः सकर्मकः इति वक्तुं शक्यते। यथा इदानीं पिबति, कं कां किम् उत्तरस्य संभावना अस्ति वा? अस्ति। तर्हि बालिका किं पिबति वदन्तु? कषायं पिबति, चायं पिबति, पानकं पिबति, जलं पिबति। उत्तरस्य संभावना अस्ति। अतः पिबति सकर्मकं क्रियापदम् अस्ति। पाने इति धातोः रूपं तत्, सः धातुः सकर्मकः। एवमेव यत्र कं कां किम् इत्यस्य उत्तरस्य संभावना नास्ति सः धातुः अकर्मकः। यथा भवति, कं भवति उत्तरमस्ति वा? नास्ति। कां भवति उत्तरमस्ति वा? नास्ति। किं भवति, कष्टं भवति, उत्तरमस्ति खलु? सत्यं, तत्र उत्तरमस्ति। परन्तु मया किम् उक्तमासीत्?
प्रथमा विभक्तेः न द्वितीया विभक्तेः किम् इत्यस्य उत्तरम् अस्ति चेत् सकर्मकम्। किं भवति? कष्टं भवति। तत्र किम् इति प्रथमा विभक्तेः रूपम् अस्ति, द्वितीया विभक्तेः रूपं न। अतः कं कां किम् इति द्वितीया विभक्तेः रूपं, तस्य उत्तरम् अस्ति चेत् सः धातुः सकर्मकः। कष्टं भवति तत्र तथा नास्ति, अतः सः अकर्मकः। एवमेव कुत्रचित् कर्मद्वयस्य संभावना भवति, तादृशाः द्विकर्मकाः भवन्ति। यथा गोपः धेनुं क्षीरं दोग्धी, भिक्षुकः धनिकं धनं याचते। दोग्धी याचते, बालकः गुरुं प्रश्नं पृच्छति। एतादृशाः दोग्धी याचते पृच्छति इत्यादयः द्विकर्मकाः इति कथ्यन्ते। एवं सकर्मकाः अकर्मकाः द्विकर्मकाः इति एतेन प्रकारेण धातूनां विभागः एकः कृतः अस्ति। धातुओं के विभाजन का एक तरीका और भी है, वह सकर्मक, अकर्मक, द्विकर्मक इस प्रकार है। इसका भी उदाहरण सहित अभ्यास आपने कर लिया है। धातूनां इट् व्यवस्थां पुरस्कृत्य सेटः, अनिटः, वेटः इत्यपि विभागस्य कश्चन क्रमः अस्ति। एवं भिन्न भिन्न प्रकारेण धातूनां विभागः कथं कर्तुं शक्यते इति वयं ज्ञातवन्तः। पुष्पं पुष्पं विचिन्वित, पुष्पं पुष्पं विचिन्वित, मूलच्छेदं न कारयेत्, मूलच्छेदं न कारयेत्, मालाकार इबारामे, मालाकार इबारामे, न यथा अंगारकारकः, न यथा अंगारकारकः। पुष्पं पुष्पं विचिन्वित, मूलच्छेदं न कारयेत्, मालाकार इवारामे, न यथा अंगारकारकः, न यथा अंगारकारकः। प्राचीन संस्कृत साहित्ये पर्यावरण विषयः अपि उक्तः अस्ति। तादृशः कश्चन श्लोकः एषः। पुष्पाणि संग्रहणीयानि चेत् कथं संग्रहणीयानि? मालाकारः आरामं गच्छति, उद्यानं गच्छति, तत्र गत्वा सस्येभ्यः एकम् एकं पुष्पं सः संगृह्णाति। तथा पुष्पं संग्रहणीयं। पुष्पं पुष्पं विचिन्वीता, मूलच्छेदं न कारयेत्। पुष्पाणि आवश्यकानि इति
सस्यस्य मूलं न छेत्तव्यं कथं न करणीयम् इत्यस्यापि एकम् उदाहरणम् अत्र दर्शितम् अस्ति। यथा अंगारकारकः अंगारकारकः अस्ति, सः अंगारं संग्रहीतुम् इच्छति, तदर्थं सः किं करोति, समग्रं वृक्षमेव कर्तयति। तथा न करणीयं पुष्पं पुष्पं विचिन्वीता इति बहु सुंदरं वर्णनम् अत्र कृतम् अस्ति। इस सुभाषित का अर्थ इस प्रकार है, यदि हमें फूल चाहिए तो जिस प्रकार मालाकार हर पौधे से फूल को एक एक करके प्रेम पूर्वक निकालता है, उसी प्रकार हमें भी निकालना चाहिए। अंगार कारक तो सारे पौधे को ही नष्ट कर देता है, हमें ऐसा बिल्कुल नहीं करना चाहिए। पूर्वं शिवगिरिः नाम कश्चन ग्रामः आसीत्। तत्र हरिदत्तः नाम ब्राह्मणः निवसति स्म। सः परमभक्तः आसीत्। एकदा हरिदत्तः नगरे भ्रमणं कुर्वन् आसीत्। कस्यचित् मांसविक्रेतुः आपणस्य पुरतः सः गच्छन् आसीत्। तदा अकस्मात् तस्य दृष्टिः मांसतोलनस्य तुलायाः उपरि पतिता। तत्र तुलायाः एकस्मिन् भागे तोलनार्थम् एका शिला स्थापिता आसीत्। हरिदत्तः पश्यति, सा शालग्रामशिला अस्ति। अतः सः तम् आपणिकं कृपया एतां शालग्रामशिलां मह्यं ददातु इति प्रार्थितवान्। तदा आपणिकः उक्तवान्, अहं तु दातुं सज्जः अस्मि, परन्तु तोलनार्थं किं करोमि इति। तदा हरिदत्तः तस्मै एकम् उत्तमम् अयःकण्डं दत्तवान्। शालग्रामं स्वीकृत्य गृहम् आगतवान्, तं पूजयितुम् आरब्धवान्। तस्मिन् दिने हरिदत्तः यदा निद्रां कुर्वन् आसीत्, तदा कञ्चित् स्वप्नं दृष्टवान्। स्वप्ने भगवान् नृसिंहः आगतः आसीत्। सः हरिदत्तम् उक्तवान्, भवान् यस्मात् आपणात् शालग्रामम् आनीतवान् तत्र एव तं नीत्वा स्थापयतु, नो चेत् भवतः सर्वनाशः भविष्यति इति। किन्तु हरिदत्तः शालग्रामं न त्यक्तवान्। तस्मात् कारणादेव अनन्तरदिने एव तस्य माता मृता अभवत्। एकस्य दिनस्य अनन्तरं तस्य पुत्रः अपि मृतः अभवत्। अकस्मात् जातेन अग्निस्पर्शेण तस्य गृहमपि दग्धम् अभवत्। अन्ते हरिदत्तः अपि पार्श्ववायुपीडितः अभवत्। एवं विपत् परम्परा एव उपस्थिता चेदपि हरिदत्तः शालग्रामं नैव त्यक्तवान्। कथमपि परिसर्पन् नदीतीरं गतवान्। तत्र विद्यमाने पर्णपुटे शालग्रामं संस्थाप्य पूजां कृतवान्। हरिदत्तस्य एतादृश्या दृढया भक्त्या प्रसन्नः नृसिंहः तस्य पुरतः प्रत्यक्षः अभवत्। सः हरिदत्तम् उक्तवान्, हरिदत्त उत्तिष्ठतु, गृहं गच्छतु, तत्र भवतः माता पुत्रः च भवतः प्रतीक्षां कुरुतः इति। स्वस्य निष्ठया सन्तुष्टः भगवान् मां परीक्षितुमेव एवं कृतवान् इति हरिदत्तः ज्ञातवान्। सः सन्तुष्टः अभवत्। भगवतः अनुग्रहेण तस्य पार्श्ववायुरोगः अपि उपशान्तः अभवत्। सः सन्तोषेण गृहमपि आगतवान्। शालग्रामं गृहे संस्थाप्य पूजाम् अनुवर्तितवान्। ततः बहुकालपर्यन्तं सः सुखेन जीवनं कृतवान्। कथा ज्ञाता वा? आम् ज्ञाता। धन्यवादः। नमो नमः। इसी के साथ यह पाठ अब यहीं समाप्त होता है। अगले पाठ में आपसे फिर मिलेंगे। तब तक के लिए धन्यवाद।